श्री हनुमति स्तोत्रम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तमेव ददाह लङ्काम्। नमामि तं प्राञ्जलिराञ्जनेयम् नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः। वज्रदेहाय कल्याणाय रामभक्ताय ते नमः। प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तमेव ददाह लङ्काम्। नमामि तं प्राञ्जलिराञ्जनेयम् नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः। वज्रदेहाय कल्याणाय रामभक्ताय ते नमः। प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तमेव ददाह लङ्काम्। नमामि तं प्राञ्जलिराञ्जनेयम् नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः। वज्रदेहाय कल्याणाय रामभक्ताय ते नमः। प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तमेव ददाह लङ्काम्। नमामि तं प्राञ्जलिराञ्जनेयम् नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः। वज्रदेहाय कल्याणाय रामभक्ताय ते नमः। प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तमेव ददाह लङ्काम्। नमामि तं प्राञ्जलिराञ्जनेयम् नानायुद्धधरुं वीरः
सर्वशास्त्र विशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः वज्रदेहाय कल्याणाय रामभक्ताय ते नमः प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः वज्रदेहाय कल्याणाय रामभक्ताय ते नमः प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः वज्रदेहाय कल्याणाय रामभक्ताय ते नमः प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः वज्रदेहाय कल्याणाय रामभक्ताय ते नमः प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अंजनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः वज्रदेहाय कल्याणाय रामभक्ताय ते नमः प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं
वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अंजनानंदनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उललङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः वज्रदेहाय कल्याणाय रामभक्ताय ते नमः प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अंजनानंदनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उललङ्घ सिन्धोः सलिलं सलिलं यः शोकवहिं जनकात्मजाय आदाय तनेव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् नानायुद्धधरुं वीरः सर्वशास्त्रविशारदः स्वरूपवान् शूरवीरो हनुमान् राक्षसान्तकः वज्रदेहाय कल्याणाय रामभक्ताय ते नमः प्राणदात्रे नमस्तुभ्यं हनुमन् राक्षसान्तक यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् इति श्री हनुमति स्तोत्रम् सम्पूर्णम्।